नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं 52 सर्गः। सीताविक्रोशः। तमल्पजीवितं गृध्रं स्फुरन्तं राक्षसाधिपः ददर्श भूमौ पतितं समीपे राघवाश्रमात् सातुताराधिपमुखी रावणेन समीक्ष्यतं गृत्रराजं विनिहतं विललापसुदुःखिताम् आलिङ्ग्य गृध्रं निहतं रावणेन बलीयसा विललापसुदुःखार्ता सीता शशिनिबाननां निमित्तं लक्षणं स्वप्नं शकुनिस्वरदर्शनम् अवश्यं सुखदुःखेषु नराणां प्रतिदृश्यते। नूनं राम न जानासि महद्व्यसनमात्मनः धावन्ति नूनं काकुस्थं मदर्थं मृगपक्षिणः। अयं हि कृपया राम मां द्रातुम् अभिसङ्कतः शेते विनिहतो भूमौ ममाभाग्याद्विहङ्गमः। त्राहि मामद्य काकुस्थ लक्ष्मणेति वराङ्गना सुसंत्रस्ता समाक्रन्दत् शृण्वतां तु यतान्तिके तां क्लिष्टमाल्याभरणां विलपन्तीमनादवन् अभ्यधावत वैदेहीं रावणो राक्षसाधिपः तां लतामिव वेष्टन्तीम् आलिङ्गन्ति महाद्रुमान् मुञ्च मुञ्चेति बहुशः प्रवदन् राक्षसाधिपः क्रोशन्तीं राम रामेति रामेण रहितां वने जीवितान्ताय केशेषु जग्राहान्तकसन्निभः। प्रतर्शितायां सीतायां बभूव सचराचरं जगत्सर्वमर्यादं तमसान्देन संवृतं नवातिमारुतस्तत्र निष्प्रबोद्बुद्धिवाकरः दृष्ट्वा सीतां परामृष्टां दीनां दिव्येन चक्षुषां कृतं कार्यमिति श्रीमान् व्याजहार पितामहः। प्रहृष्टा व्यदिताश्चासन् सर्वे ते परमर्षयः दृष्ट्वा सीतां परामृष्टां दण्डकारण्यवासिनः रावणस्य विनाशं च प्राप्तं बुद्ध्वा यदृच्छया सतुतां राम रामेति रुदन्तीं लक्ष्मणेति च जगामादाय चाकाशं रावणो राक्षसेश्वरः। तप्ताभरणवर्णाङ्गी पीतकौशेयवासिनी रराज राजपुत्री तु विद्युत्सौदामिनी यताम् उद्धूतेन च वस्त्रेण तस्यापि तेन रावणः अधिकं प्रतिबभ्राज गिरिर्दीप्त इवाग्निना तस्या परमकल्याण्याः ताम्राणि सुरभीनि च पद्मपत्राणि वैदेह्याः अभ्यकीर्यन्त रावणं तस्या कौशेयमुद्धूतम् आकाशे कनकप्रभं बभौ चादित्यरागेण ताम्रमप्रमिवादभे तस्या तद्विमलं वक्त्रम् आकाशे रावणाङ्ककं न रराज विना रामं विनालमिव पङ्कजं बभूव जलदं नीलं भित्त्वा चन्द्र इवोदितः सुललाटं सुकेशान्तं पद्मकर्बाभमव्रणम् शुक्लैः सुविमलैर्दन्तैः प्रभावद्भिरलङ्कृतं तस्या सुनयनं वक्त्रम् आकाशे रावणाङ्ककं रुदितं व्यभमृष्टास्रं चन्द्रवत् प्रियदर्शनं सुनासं चारुताम्रोष्टम् आकाशे हाटकप्रभं राक्षसेन्द्रसमाधूतं तस्या तद्वदनं शुभं शुशुभेन विना रामं दिवा चन्द्र इवोदितः साहेमवर्णा नीलाङ्गं मैथिली राक्षसाधिपं शुशुभे काञ्चनी काञ्ची नीलं गजमिवाश्रिता सा पद्मगौरी हेमाभा रावणं जनकात्मजा
विद्युद्दनमिवाविश्य शुशुभे तप्तभूषणा तस्याभूषणघोषेण वैदेह्या राक्षसादिवः बभौ स चपलो नीलः स घोष इव तोयदः उत्तमाङ्गच्युता तस्याः पुष्पवृष्टिसमन्ततः सीताया ह्रियमाणायाः पपादधरणीतले सा तु रावणवेगेन पुष्पवृष्टिसमन्ततः समदूता दशग्रीवं पुनरेवाभ्यवर्तत अभ्यवर्तत पुष्पाणां दारावैश्रवणानुजं नक्षत्रमालाभिमला मेरुं नगमिवोन्नतं चरणान्नूपुरं भ्रष्टं वैदेह्या रत्नभूषितं विद्युन्मण्डलसङ्काशं पपादमधुरस्वनं तरुप्रवालरक्तासा नीलाङ्गं राक्षसेश्वरं प्राशोभयत वैदेही गजं कक्ष्येव काञ्चनी तां महोल्कामिवाकाशे दीप्यमानां स्वतेजसा जहाराकाशमाविश्य सीतां वैश्रवणानुजः तस्यास्तान्यग्निवर्णानि भूषणानि महीतले सकोशान्यवशीर्यन्त क्षीणास्तारा इवाम्बरान् तस्यास्तनान्तरात् भ्रष्टः कारस्ताराधिपद्युतिः वैदेह्या निपतन् भाति गङ्गेव गगनाच्युताम् उत्पादवादाभिहतां नानाद्विजगणायुताः माभैरिति विदूदाग्राः व्याजह्रुरिव पादपाः नलिन्योद्वस्तकमलाः त्रस्तमीनजलेचराः सखीमिव गदोच्छ्वासाम् अन्वशोचन्तमैथिलीं समन्तादभिसम्पत्य सिंहव्याघ्रमृगद्विजाः अन्वदावंस्तथा रोषान् सीतां छायानुगामिनः जलप्रपादाश्रमुखाः शृङ्गैरुच्छ्रितबाहवः सीतायां ह्रियमाणायां विक्रोशन्तीव पर्वताः ह्रियमाणां तु वैदेहीं दृष्ट्वा दीनो दिवाकरः प्रदित्वस्तप्रभः श्रीमान् आसीत् पाण्डरमण्डलः नास्ति धर्म कुतः सत्यं नार्जवं नानृशं सता यत्र रामस्य वैदेहीं भार्यां हरति रावणः इति सर्वाणि भूतानि गणशः पर्यदेवयन् वित्रस्तका दीनमुखाः रुरुदुर्मृगपोतकाः उद्वीक्ष्योद्वीक्ष्य नयनैः अस्रपादाविलेक्षणाः सुप्रवेभिदगात्रा च बभूवुर्वनदेवताः विक्रोशन्तीं दृढं सीतां दृष्ट्वा दुःखं तथा गदां तां तु लक्ष्मणरामेति क्रोशन्ती मधुरस्वरम् अवेक्षमाणा बहुशो वैदेहीं धरणीतलं स तामाकुलकेशान्तां विप्रमृष्टविशेषकां जगारात्मविनाशाय दशग्रीवो मनस्विनीं ततस्तु सा चारुदधी शुचिस्मितां विनाकृता बन्धुजनेन मैथिली अपश्यति राघवलक्ष्मणावुभौ विवर्णवक्त्रा भयभारपीडिता। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे सीताविक्रोशो नाम 52 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।